गोविंदाय नमः। आता हात जोडून देवीचं स्मरण करा। विष्णवे नमः, मधुसूदनाय नमः, विक्रमाय नमः, वामनाय नमः, श्रीधराय नमः, श्रीवीराय नमः, पद्मनाभाय नमः, दामोदराय नमः, दर्शनाय नमः, वासुदेवाय नमः, अच्युताय नमः, अनिरुद्धाय नमः, पुरुषोत्तमाय नमः, योगनाय नमः, नरसिंहाय नमः, अच्युताय नमः, नारायणाय नमः, वीराय नमः, हरे नमः, श्रीकृष्ण परमात्मने नमः। भगवते वासुदेवाय नमो नमः। गणपतीला नमस्कार करा। त्यानंतर महाकाली, महालक्ष्मी, महासरस्वती यांना नमस्कार करा आणि आपल्या गुरुला नमस्कार करा, आपल्या वाडवडिलांना नमस्कार करा। श्रीमन महागणाधिपतये नमः, लक्ष्मी नारायणाभ्यां नमः, महेश्वराभ्यां नमः, वाणी हिरण्यगर्भाभ्यां नमः, श्री पुरंदराभ्यां नमः, माता पितृचरणकमलेभ्यो नमः, इष्टदेवताभ्यो नमः, देवताभ्यो नमः, रामदेवताभ्यो नमः, देवताभ्यो नमः, वासुदेवताभ्यो नमः, देवताभ्यो नमः, सर्वेभ्यो देवेभ्यो नमो नमः। देवेभ्यो ब्राह्मणेभ्यो नमो नमः। पुण्याहं दीर्घायुरस्य भवन्तो भवन्तो पुण्याहं दीर्घायुरस्तु सुमुखश्चैव दन्तश्च कपिलो गजकर्णकः विकटो